हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामने एं यस्यां हिरण्यं विन्दे यङ्गामश्वं पुरुषानहम् अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी जुषितां कांसोऽस्मितां हिरण्यप्राकारामार्द्रा ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासामशसा ज्वलन्तीं श्रियं लोके देवजुष्टमुदारां तां पद्मनेमीं शरणमहं प्रपद्ये। अलक्ष्मेर्मे निश्चितां त्वां पृणे। आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मेः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे। हृत्पिपासामलां ज्येष्ठामलक्ष्मीर्नाशयामहम् अबोधिवसमृद्धिं च सर्वान् निर्णुत मे गृहात्। गन्धद्वारान् दुरादर्शान् नित्यपुष्टां करीषिणे एम् ईश्वरेकं सर्वभूतानां तामिहोपह्वये श्रियं मनसः काममाकोतिं वाचः सत्यमशीमहि पशूनागं रूपमन्नः समयि श्रीश्रियतां मिषः। कर्दमेन प्रजाभूता मयि सम्भवकर्दम श्रियं वासे मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्लेतव समे गृहे निज देवीं मातरं श्रियं वासे मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गळां पद्ममालिनीं चन्द्रामिरण्मयीं लक्ष्मीं जातवेदो मावह आर्द्रां यत्करणीं मिष्टिं सुवर्णां हेममालिनीं सूर्यामिरण्मयीं लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामने एं यस्यां हिरण्यं प्रभूतं गावो दास्योष्वा आन्विन्देयं पुरुषानहम् यशुचिप्रियतो भूत्वा जुहुयादा आद्यमन्वहम् श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत्। आनन्दकर्दमश्चैव चिक्लीतवसमे गृहे च देवीं मातरं श्रियं वासे मे कुले आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यामिरण्मयीं लक्ष्मीं जातवेदो मावह पद्मानने पद्मओरो पद्मा आक्षी पद्मसम्भवे त्वं मां भजस्व पद्माक्षी येन सौख्यं लभाम्यहम्। अश्वदायी च गोदायी धनदायी महाधने धनं मे जुषतां देवी सर्वकामांश्च देहि मे। पुत्रपौत्रधनं धान्यं हस्तेष्वाजाविगोरतं प्रजानां भवसि माता आयुष्मन्तं करोतु मां। चन्द्राभां लक्ष्मीशानां सूर्याभां श्रियमीश्वरीं चन्द्रसूर्याग्निसर्वाभां श्रीमहालक्ष्मी उपास्महे। धनमग्रे धनं वायुः धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिः वरुणं धनमश्रुते। वैनतेय सोमं पिब सोमं पिबतु वृत्रः सोमं धनस्य सोमनो मह्यं ददातु सोमने। न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तुते। सरसिजनलये सरोजहस्ते धवलतरां शुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यं। विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां विष्णोप्रियसखीं देवीं नमाम्यच्युतवल्लभां। महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। श्रीर्वर्चस्वमायुष्यमारोग्यमाभिधात् शोभमानं महीयते। धनं धान्यं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः ऋणरोगादिदारिद्र्या पापक्षुध अपमृत्यवः भयशोकमनस्तापा शस्यन्तु मम सर्वदा। श्रिये जातश्रिय अनिर्याय श्रियं वयो जरितृभ्यो ददाति। श्रियं वसाना अमृतत्वमायन् भवन्ति सत्या समिधा मितद्रौ श्रिय एवैनं तच्छ्रियमा आददाति सन्ततमुचावषट्कृतं सन्तत्यै सन्धीयते प्रजया पशुभिर्य एवं वेद। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। हरिः ॐ।